श्रीवत्सवक्षसे श्रीमङ्गलाय सर्वेषाम् श्रीरङ्गेशाय मङ्गलम् श्रियत्कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् अष्टश्रेष्ठनकस्तूरी वासनाद्वासितोरसे श्रीहस्तगिरिनाराय देवराजाय मङ्गलम् कमलाकुटकस्तूरी गर्धमाङ्कृतवक्षसे ज्ञानमातृनिवासाय सम्पत्पुत्राय मङ्गलम् नीलाचलनिवासाय नित्याय परमात्मने जगन्नाथाय मङ्गलम् शोच्छिष्टमालिकाम् बन्धगन्धबन्धुररिष्णवे विष्णुदत्ततनूरारे गोदारे नित्यमङ्गलम् श्रीनगर्याम् महापुर्याम् ताम्रवर्ण्यवोत्तरे तटे श्रीचन्द्रनिपदपनित्यसात्विकये वितर्क्याय महाप्राज्ञे भाष्यकाराय मङ्गलम् मङ्गलाशासनपरेमराचार्य पुरोगमे सर्वैश्च पूर्वैराचार्ये सत्कृतायास्तु मङ्गलम् गोविन्द ఏడుకొండలవాడ ఆపదముక్కులవాడ అనాథరక్షక గోవింద లక్ష్మీ వెంకటరమణ గోవింద గ్రవాహం వత్సవందన విష్ణోర్య పరమం పదం पर्याप्य अनन्तरारार सर्वस्तोमो निरात्र उत्तममहर्भवति सर्वस्याद्ये सर्वस्सरिद्धे सर्वमेव रेण आप्नोति सर्वं देने नारायणाय विद्महे वासुदेवाय धीमहि विद्महे विष्णुपत्नीय धीमहि महादेव्यै विद्महे श्रीभूसख्यै धीमहि विद्महे महाज्वालाय धीमहि देव्यानन्दभोगोऽस्तु देव्यानन्दनन्दभोगोऽस्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु ஓலமட்டானங்கள் கூறுவார் வார்த்தைகளை கொண்டு நீ தேறி எங்கள் ஞானத்தே